अहं स्मरामि शिवमेकम् अनादि आद्यं वेदान्त वेद्यम् अनघपुरुषं नामादि भेदरहितं षड्भावशून्यं संसार रोग हरम औषधम अद्वितीयम। संसार के रोगों का हरण करने वाले अद्वितीय औषधि स्वरूप बाबा वैद्यनाथ जयकार। माता जय दुर्गा हृदयापीठ शक्तिपीठ की जय जयकार। हरिहर मिलन सली श्री हरि नारायण की जय जयकार। जय वैद्यनाथ, जय वैद्यनाथ। जय बाबा वैद्यनाथ। प्रियाणां त्वा प्रियपतिगुं हवामहे, निधीनां त्वा निधिपतिगुं हवामहे। वशो ममाहमजानि गर्भतमा त्वमजासि गर्भतं मा। आयङ्गोः कृष्णक्रमी दशतं मातरं पुरः पितरं च प्रयन् स्वः। ॐ भू ॐ भवा ॐ स्वः। हरि ॐ नमस्ते। रुदमन्यभूतोदैकवे नमः, बाहुभ्यामुदते नमः। जाते रुदशिवा तनूरघोरा पापकाशिनी दयानसनवासन्तमया गिरिसन्ताभिजागसी जामिगुं गिरिसन्तहते शिवाङ्गिर्ददा।